The ancient Indian philosophy used to consist of the ultimate three books known as Prasthanatrayam. Prasthanatrayam are number one, Bhagavad Gita, number two, Brahma Sutras, and number three, Upanishads. According to another system of thinking, Mahabharata, the great epic, also consisted of three ratnas or three gems. These three gems are Bhagavad Gita, Sanatsujatiyam, and Sahasranamas. For all these things, Adi Shankara has written commentaries or bhashyas. Now we are going to listen to Adi Shankaracharya's bhashyam on Bhagavad Gita. Srimad Bhagavad Gita Shankara Bhashyam. Om Narayana Paro Vyakta Dandam Avyakta Sambhavam Andasyantastvime Lokaha Saptadvipa Cha Medini. Sa Bhagavan Sruštvaidam Jagat Tasya Cha Sthitim Chikirshuh मरीच्यादीन् अग्रे स्पृष्ट्वा प्रजापतीन् प्रवृत्तिलक्षणम् धर्मम् ग्राहयामास वेदोक्तम् ततः अन्यान् च सनकसनन्दनादीन् उत्पाद्य निवृत्तिलक्षणम् धर्मम् ज्ञानवैराग्यलक्षणम् ग्राहयामास द्विविधो हि वेदोक्तो धर्मः प्रवृत्तिलक्षणो निवृत्तिलक्षणश्च जगतः स्थितिकारणम् प्राणिनाम् साक्षादभ्युदयनिश्रेयसहेतुः यः स धर्मो ब्राह्मणाद्यैः वर्णिभिः आश्रमिभिश्च श्रेयोर्थिभिः अनुष्ठीयमानः दीर्घेण कालेन अनुष्ठातॄणाम् कामोद्भवात् हीयमानविवेकविज्ञानहेतुकेन अधर्मेण अभिभूयमाने धर्मे प्रवर्धमाने च अधर्मे जगतः स्थितिम् परिपिपालयिषुः स आदिकर्ता नारायणाख्यो विष्णुः भौमस्य ब्रह्मणो ब्राह्मणत्वस्य रक्षणार्थम् देवक्याम् वसुदेवातंशेन कृष्णः किल सम्बभूव ब्राह्मणत्वस्य हि रक्षणेन रक्षितः स्यात् वैदिको धर्मः तदधीनत्वात् वर्णाश्रमभेदानाम् स च भगवान् ज्ञानैश्वर्यशक्तिबलवीर्यतेजोभिः सदा सम्पन्नः त्रिगुणात्मिकाम् वैष्णवीम् स्वाम् मायाम् मूलप्रकृतिम् वशीकृत्य अजः अव्ययो भूतानाम् ईश्वरो नित्यशुद्धबुद्ध मुक्तस्वभावः अपि सन् स्वमायया देहवानिव जात इव च लोकानुग्रहम् कुर्वन् इव लक्ष्यते स्वप्रयोजनाभावे अपि भूतानुजिघृक्षया वैदिकम् हि धर्मद्वयम् अर्जुनाय शोकमोहमहोदधौ निमग्नाय उपदिदेश गुणाधिकैः हि गृहीतः अनुष्ठीयमानश्च धर्मः प्रचयम् गमिष्यति इति तम् धर्मम् भगवता यथोपदिष्टम् वेदव्यासः सर्वज्ञो भगवान् गीताख्यैः सप्तभिः श्लोकशतैः उपनिबबन्ध तदिदम् गीताशास्त्रम् समस्तवेदार्थसारसङ्ग्रहभूतम् दुर्विज्ञेयार्थम् तदर्थाविष्करणाय अनेकैः विवृतपदपदार्थवाक्यार्थन्यायमपि अत्यन्तविरुद्धानेकार्थत्वेन लौकिकैः गृह्यमाणम् उपलभ्य अहम् विवेकतः अर्थनिर्धारणार्थम् सङ्क्षेपतो विवरणम् करिष्यामि तस्यास्य गीताशास्त्रस्य सङ्क्षेपतः प्रयोजनम् परम् निःश्रेयसम् सहेतुकस्य संसारस्य अत्यन्तोपरमलक्षणम् तच्च सर्वकर्मसन्न्यासपूर्वकात् आत्मज्ञाननिष्ठारूपात् धर्मात् भवति
तथा इममेव गीतार्थधर्मम् उद्दिश्य भगवता एव उक्तम् स हि धर्मः सुपर्याप्तो ब्रह्मणः पदवेदने इति अनुगीतासु। किञ्च अन्यदपि तत्रैव उक्तम् नैव धर्मेण चाधर्मेण चैव हि शुभाशुभी यस्यादेकासने लीनस्तूष्णीम् किञ्चिदचिन्तयन् ज्ञानम् सन्न्यासलक्षणम् इति च। इह अपि च अन्ते उक्तम् अर्जुनाय सर्वधर्मान् परित्यज्य मामेकम् शरणम् व्रज इति। अभ्युदयार्थः अपि यः प्रवृत्तिलक्षणो धर्मो वर्णाश्रमान् च उद्दिश्य विहितः स देवादिस्थानप्राप्तिहेतुरपि सन् ईश्वरार्पणबुद्ध्या अनुष्ठीयमानः सत्त्वशुद्धये भवति फलाभिसन्धिवर्जितः।